श्री गुरुभ्यो नमः। आचार्य मतपाथोधौ बालानपि निनीशतां धीमतां कोपि गोपालपोतः पोत इवास्तुनः। मानमेयोदयस्य पूर्वार्धं पठन्तः स्मः वयं, यस्मिन् षण्णां प्रमाणानां परिचयः कृतः अस्ति। तत्रापि षष्ठं प्रमाणम् अभावाख्यं दिनद्वयात् निरूप्यमाणम् अस्ति। तत्र अस्माभिः एतावत् पर्यन्तं यद्यत् अवलोकितं तत् संक्षेपेण स्मारयितुम् इच्छामि। अनुपलब्धिः इति पदस्य ज्ञानाभावः इत्यर्थः। अनुपलब्धिप्रमाणम् अभावं गृह्णाति इति व्यवहारः अस्ति। तर्हि अत्र प्रमाणम् अपि अभावात्मकं, प्रमेयम् अपि अभावात्मकम् इति स्मर्तव्यम्। इत्येको एकः अंशः। अपरस्तु अंशः अनुपलब्धिमात्रम् अभावं गृह्णाति इति न, किन्तु योग्यानुपलब्धिः अभावज्ञानार्थम् अपेक्षिता। तत्रापि योग्यता निश्चयः अपेक्षितः। अनुपलब्धिस्तु स्वरूपेण कारणम् इत्यपि अस्माभिः पठितम्। इन्द्रियादीनां का अपेक्षा इति एकः तार्किकाणां प्रश्नः अस्ति। तस्य उत्तरं ह्यः एव अस्माभिरवगतं। योग्यता निश्चयार्थम् एव इन्द्रियाणि व्याप्रियन्ते, न तु अभावग्रहणार्थम्। अभावेन सह इन्द्रियस्य सन्निकर्षो नास्ति इति कृत्वा। एवञ्च योग्यानुपलब्धिः इत्यत्र योग्यता ज्ञाता सति अभावग्रहं प्रति सहकारी कारणम्, अनुपलम्भस्तु स्वरूपेण अभावस्य बोधकः इत्यपि अस्माभिः दृष्टम्। स च उपलम्भाभावः अथवा अनुपलब्धिः द्विविधा वर्तते। यस्मात् ज्ञानं द्विविधं तस्मात् ज्ञानाभावोऽपि द्विविधः इति वक्तुं शक्यते। प्रमाणाभावः स्मरणाभावश्चेति द्वैविध्यं वर्तते उपलम्भाभावस्य। प्रमाणाभावरूप अनुपलब्धि प्रमाणेन घटाद्यभावः कथं वेदितुं शक्यते इति प्रथमकक्षायां दृष्टम्। स्मरणाभावरूप अनुपलब्धि प्रमाणेन कीदृशं ज्ञानं जायते। सायंकाले प्रातःकाले मैत्रो नासीत् इत्याकारकं ज्ञानं जायते इति उदाहरणं ह्यः अस्माभिः अवलोकितम्। अनन्तरं नैयायिकैः अभावस्य प्रत्यक्षत्वं साधयितुं कानिचित् अनुमानानि उपन्यस्तानि आसन्। तेषु अनुमानेषु के दोषाः भवन्ति इत्येतदपि ह्यः अस्माभिः अवलोकितम् आसीत्। तत्र अन्तिमं स्थलं पुनरेकवारं पठित्वा अग्रिमं विचारं प्रति अद्य वयं प्रविशामः। पश्यन्तु, अन्ततो गत्वा एकम् अनुमानं नैयायिकानाम् इत्थम् उपन्यस्तमासीत्। चक्षुः अभावग्राहकम् इन्द्रियत्वात् मनोवत् इति अनुमानं तार्किकैः प्रयुक्तम्। चक्षुः इति पक्षः अभावग्राहकत्वं साध्यते, इन्द्रियत्वेन हेतुना साध्यते। साध्यहेतोः व्याप्तिः क्व गृहीता इत्युक्ते मनसि गृहीता। मनसि इन्द्रियत्वम् अपि वर्तते, अभावग्राहकत्वं च वर्तते। तस्मात् यत्र मनसि इन्द्रियत्वं तत्र मनसि अभावग्राहकत्वम् इति व्याप्तिः अस्ति। यः व्याप्तिं जानाति सः एतादृश अनुमानेन
चक्षुषः अभावग्राहकत्वम् अनुमातुं शक्नोति इति आशयेन तार्किकाः अनुमानम् इदं रचितवन्तः सन्ति। पश्यन्तु, यानि पुनः चक्षुः अभावग्राहकम् इन्द्रियत्वात् मनोवत इत्यादीनि अनुमानानि तानि सर्वाण्यपि विरुद्धानि, अत्र विरोधः इति हेत्वा भासो वर्तते। इत्युक्ते साध्याभावव्याप्यः हेतुः उच्यमानः अस्ति नैयायिकैः। विरोधः इति दोषः, हेतोर्दोषः कुत्र भवति इत्युक्ते प्रसिद्धं स्थलं वयं जानीमः। शब्दः नित्यः, क्षम्यतां, सम्यक्, शब्दः नित्यः कृतकत्वात् इति। इदानीं कृतकत्वम् इति यः हेतुः, जन्यत्वम् इति तस्य अर्थः, अयं हेतुः अनित्यत्वं खलु साधयितुं क्षमते, नित्यत्वं साधयितुं न क्षमते। तर्हि साध्याभावव्याप्यो हेतुः विरुद्धः इति उक्तरीत्या प्रकृतेऽपि हेतुः विरुद्धः। इन्द्रियत्वेन हेतुना अभावग्राहकत्वं नैव अनुमातुं शक्यते इति स्थितिः। कथं, तत्र कः दोषः? विरोधः इति तदेव उपपादयन्ति। तानि सर्वाणि सम्बद्धस्यैव इन्द्रियस्य ग्राहकत्वात्। इन्द्रियं किं गृह्णाति? सम्बद्धं गृह्णाति इति नियमः। इन्द्रियेण यस्य सन्निकर्षो जातः तदेव इन्द्रियेण योग्यं सर्वं ग्रहीतुं शक्यते इति स्थितिः। इन्द्रियस्य येन सह सम्बन्धो नास्ति तत् इन्द्रियेण ग्रहीतुं न शक्यते इति ज्ञातव्यम्। तर्हि अभावेन सह सन्निकर्षो भवति वा इत्युक्ते न भवति इति अग्रे उच्यते। पश्यन्तु, सम्बद्धस्यैव इन्द्रियस्य ग्राहकत्वात्। इन्द्रियं तादृशमेव विषयं गृह्णाति यत्र इन्द्रियसन्निकर्षः, इन्द्रियसम्बन्धो वर्तते। अभावेन सह इन्द्रियसन्निकर्षः अस्ति वा? नास्ति इति ब्रूमः। अभावेन सम्बन्ध अनभ्युपगमात्। इन्द्रियस्य अभावेन सह सम्बन्धः अस्माभिः मीमांसकैः नाङ्गीक्रियते। कुतः नाङ्गीक्रियते? किं तत्र कारणम् इत्युक्ते, यदि इन्द्रियस्य अभावेन सह सम्बन्धो भवति इति नैयायिकाः वदन्ति, तर्हि कः सम्बन्धः इति ते प्रष्टव्याः। तत्र नैयायिकैः उच्यते विशेषणविशेष्यभावः सन्निकर्षः इति। पश्यन्तु, इदम् एकं ह्यः अपि मया उक्तम्, अद्य पुनः स्मारयामि। विशेषणविशेष्यभावः तयोरेव भवितुम् अर्हति ययोः अन्यः कश्चित् सम्बन्धः प्राक् सिद्धः वर्तते। उदाहरणार्थं घटवद्भूतलं, घटभूतलयोः संयोगः अस्ति इति कृत्वा घटभूतलयोः विशेषणविशेष्यभावो भवति। एवमेव नीलमुत्पलं, नैल्यं यत् रूपं वर्तते तस्य उत्पलेन सह समवायसम्बन्धः अस्ति इति कृत्वा द्वयोः विशेषणविशेष्यभावो भवति। तर्हि इन्द्रियस्य अभावेन सह सम्बन्धः, विशेषणविशेष्यभावसम्बन्धः वक्तव्यः चेत् आदौ अन्यः कश्चित् सम्बन्धः अस्ति इति वक्तव्यम्। किमर्थं? विशेषणविशेष्यभावः सन्निकर्षः सम्बन्धान्तरपूर्वकः इति नियमः अस्ति इति कृत्वा। तर्हि इन्द्रियस्य अभावेन सह कश्चित् सम्बन्धः प्राक् एव सिद्धः चेदेव विशेषणविशेष्यभावः सन्निकर्षः तत्र भवितुम् अर्हति इति आशयेन इयं पङ्क्तिः लिखिता। विशेषणविशेष्यभावरूपसम्बन्धस्य च सम्बन्धान्तरपूर्वकत्वनियमात् विशेषविरुद्धानि कानि? पूर्वोक्तानि अनुमानानि। इदं ह्यः अस्माभिः एतावत् पर्यन्तं चिन्तितमासीत्। अद्य अन्तिमः विचारः वर्तते। आदौ नैयायिकोक्ते प्रथमे अनुमाने कश्चित् दोषः उच्यते, तं दोषं प्रथमतः पश्यामः। तत्र प्रथमम् अनुमानं न्यायकुसुमाञ्जलिकारैः यत् निरूपितम् आसीत्, प्रतिपत्तेरापरोक्ष्यात् इति तैः हेतुः उक्तः। अनुमानप्रयोगः कीदृशः आसीत्? अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात् घटवत् इति अनुमानम् आसीत्। अभावः, अभावं पक्षीकृत्य प्रत्यक्षत्वं तत्र साध्यते अपरोक्षप्रतीतत्वेन हेतुना। उदाहरणं किं? दृष्टान्तः कः? घटः इति, घटवत् इति उक्तं। पश्यन्तु, अत्र एकः दोषः अस्ति। कः दोषः? उपाधिरस्ति इति मीमांसकाः वदन्ति। कः उपाधिः अस्ति? इन्द्रियसम्बन्धयोग्यत्वम् उपाधिः अस्ति।
पश्यन्तु, इदं सम्यक् ज्ञातव्यं चेत् अनुमानप्रयोगः स्मर्तव्यः। उपाधिः कः, कः धर्मः उपाधित्वेन आक्षिप्तः इति ज्ञातव्यम्। उपाधिलक्षणस्य तत्र समन्वयो भवति न वा इति ज्ञातव्यम्। अत्यन्तं सरलः विचारः अस्ति। यैः तर्कसङ्ग्रहादिकं सम्यक् साधितम् अस्ति तेषां क्लेश एव न स्यात् इति चिन्तयामि। अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात् घटवत् इति अनुमानम्। कः उपाधिः मीमांसकेन उच्यते? इन्द्रियसम्बन्धयोग्यत्वम्। एकं तत्र आङ्ग्लभाषायां वदन्ति खलु हिंट, एकं हिंट वदामि। कश्चित् धर्मः उपाधिः न वा इति कथं ज्ञातव्यं? सः धर्मः दृष्टान्ते अस्ति, पक्षे नास्ति चेत् प्रायः सः धर्मः उपाधिर्भवति इति स्थितिः। लक्षणादिकं तु अनन्तरं परिशीलयितुं शक्यते, किन्तु सामान्यतः कश्चित् धर्मः दृष्टान्ते अस्ति किन्तु पक्षे नास्ति चेत् सः उपाधित्वेन उद्भावयितुं शक्यते इति स्थितिः। प्रकृते इन्द्रियसम्बन्धयोग्यत्वम् उपाधिः। इदानीं घटे अस्ति, घटस्य इन्द्रियसम्बन्धयोग्यत्वं वर्तते, अभावे तावत् नास्ति। पूर्वोक्तरीत्या अभावेन सह इन्द्रियस्य सम्बन्धो नास्ति। तर्हि इन्द्रियसम्बन्धयोग्यत्वं पक्षे अभावे नास्ति, दृष्टान्ते वर्तते। तर्हि दृष्टान्त अन्तर्भावेण साध्यव्यापकता वक्तव्या, पक्षान्तर्भावेण साधन अव्यापकता वक्तव्या इति नैयायिकानां मर्यादाम् आश्रित्य प्रकृत अनुमाने इन्द्रियसम्बन्धयोग्यत्वम् उपाधिरस्ति। अस्तु, सोपाधिकत्वादयं हेतुः व्याप्यत्वा सिद्धः। पश्यतु, अनुमानप्रकरणे अस्माभिः चिन्तितं स्यात् निरुपाधिकसम्बन्धः व्याप्तिः इति। प्रकृते तु उपाधिः वर्तते, सोपाधिकः सम्बन्धः व्याप्तिः नास्ति। हेतोः साध्यं प्रति साध्यनिरूपितव्याप्यत्वम् असिद्धम् इति आशयेन अग्रिमा कारिका रचिता अस्ति। पुनः स्मरन्तु, अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात् घटवत् इत्यनुमाने इन्द्रियसम्बन्धयोग्यत्वम् उपाधिः घटे अस्ति, अभावे नास्ति। तर्हि व्याप्यत्वा सिद्धः इति दोषः प्रकृत अनुमाने अस्ति इति मीमांसकाः वदन्ति। पश्यन्तु, कारिकां पठामि। अपि च इन्द्रियसम्बन्धयोग्यता एव हि वस्तुनः प्रत्यक्षत्वे उपाधिः स्यात्। व्याप्त्यसिद्धास्ततोऽखिलाः। पूर्वोक्तम् अनुमानं तत्सदृशं च अन्यदपि अनुमानं यत् नैयायिकैरुच्यते तत्र व्याप्यत्वा सिद्धिरिति दोषो भवति। किमर्थं? प्रत्यक्षत्वे साधनीये अपरोक्षप्रतीतत्वं न पर्याप्तं, किन्तु किम् अपेक्षितम्? इन्द्रियसम्बन्धयोग्यत्वं। यत्र यत्र इन्द्रियसम्बन्धयोग्यत्वम् अस्ति तत्र तत्र अपरोक्ष किं प्रत्यक्षत्वं वर्तते। प्रत्यक्षत्वं साधयितुम् अपरोक्षप्रतीतत्वम् इति हेतुः न वक्तुं शक्यते, यतोहि अपरोक्षप्रतीतत्व हेतौ निरूपाधिकसम्बन्धो नास्ति, सोपाधिकसम्बन्धः अस्ति। इदं तैरेव अवगन्तुं शक्यते यैः अनुमानप्रकरणस्य आदौ निरुपाधिकः सम्बन्धः व्याप्तिः इति अयम् अंशः सम्यक् गृहीतः अस्ति। सरलया भाषया वक्तव्यं चेत् पूर्वोक्ते अनुमाने उपाधिरस्ति। अयं धर्मः उपाधिः भवति न वा इति कथं ज्ञातव्यं? दृष्टान्ते अस्ति, पक्षे नास्ति चेत् प्रायः सः धर्मः उपाधिर्भवति। प्रकृत अनुमाने इन्द्रियसम्बन्धयोग्यता उपाधिः। इदमेव ग्रन्थकारैरुच्यते अपि चेन्द्रियसम्बन्धयोग्यतैव हि वस्तुनः प्रत्यक्षत्वे उपाधिः स्यात् व्याप्त्यसिद्धास्ततोऽखिलाः। व्याप्त्यसिद्धाः इति पदं प्रयुक्तं, व्याप्यत्वासिद्धः इत्येव तस्य अर्थः। तर्हि इदानीम् एतदुपरि प्रश्नः, अभावे इन्द्रियसम्बन्धयोग्यत्वं नास्ति इति कथं वक्तुं शक्यते? विशेषणविशेष्यभावः सम्बन्धः अस्ति इति खलु अहं वदामि इति तार्किकः प्रश्नं करोति। ननु विशेषणविशेष्यभावो नाम सम्बन्धः अस्त्येव इति तार्किकाणां मतम्। वस्तुतः तदस्माभिः खण्डितं, किन्तु पुनरपि पृच्छति, तर्हि प्रकारान्तरेण उत्तरं वक्तव्यम् आपतति। पूर्वम् अस्माभिः किम् उक्तमस्ति? इन्द्रियस्य अभावेन सह विशेषणविशेष्यभावः सम्बन्धः न भवितुम् अर्हति। कुतः? किं कारणमुक्तमासीत्? यतोहि विशेषणविशेष्यभावः सम्बन्धान्तरपूर्वकः। यत्र यत्र लोके विशेषणविशेष्यभावः प्रसिद्धः अस्ति तत्र अन्योपि सम्बन्धः प्राक् अस्ति चेदेव विशेषणविशेष्यभावः भवितुम् अर्हति। इन्द्रियस्य अभावेन सह अन्यः कः सम्बन्धः अस्ति? केवलं विशेषणविशेष्यभावः इति न चिन्तनीयं, सम्बन्धान्तरं किञ्चित् वक्तव्यम् इति
उक्त्वा अस्माभिः तत् खण्डितम् आसीत्। इदानीं पुनरपि प्रश्नं करोति तार्किकः, अतः अन्यत् किञ्चित् उत्तरं वक्तव्यम् अस्ति। तदर्थम् उपक्रमः अयम्। ननु विशेषण विशेष्य भावो नाम सम्बन्धः अस्त्येव इति तार्किकाणां प्रश्नः। मैवम् इति मीमांसकाः वदन्ति। किमर्थम् इत्युक्ते अन्या एका युक्तिरुच्यते। प्रत्यक्षत्वे ह्यभावस्य स्थिते कश्चित् कथञ्चन कष्टोऽपि सन्निकर्षः स्यात् तदेव अद्यापि न स्थितम्। भोः इन्द्रियस्य अभावेन सह कः सन्निकर्षः इत्युक्ते तार्किकाः वदन्ति संयुक्त विशेषणता वा कदाचित् सन्निकर्षः, संयुक्त विशेष्यता वा सन्निकर्षः इति वदन्ति। किन्तु ज्ञानस्य आकारं दृष्ट्वा ते निर्णयं कुर्वन्ति अत्र कः सम्बन्धः। इदम् उदाहरणम् उक्त्वा वदिष्यामि। घटवत् भूतलं घटाभाववत् भूतलम् इति यदि ज्ञानस्य आकारः, तर्हि भूतलं विशेष्यतया भासते, घटाभावः प्रकारतया भासते। तर्हि चक्षुषः भूतलेन सह संयोगः अस्ति। चक्षुः संयुक्तं भूतलं, तत्र विशेषणम् अभावः, तर्हि चक्षुः संयुक्त विशेषणता अभावेन सह सम्बन्धः, संयुक्त विशेषणता सन्निकर्षः इति तार्किकाः वदन्ति। यदि तु ज्ञानस्य आकारः भूतले घटो नास्ति, भूतले घटाभावः इति यदि ज्ञानस्य आकारः, तदानीं भूतलं विशेषणतया भाति, घटाभावः विशेष्यतया भाति। तर्हि चक्षुस्संयुक्ते भूतले विशेष्यत्वेन विशेष्यः वर्तते अयम् अभावः। तर्हि तादृशस्थले तार्किकाः किं वदन्ति, अत्र संयुक्त विशेष्यता सन्निकर्षः इति वदन्ति। इत्युक्ते ज्ञानस्य आकारं दृष्ट्वा अनन्तरं कः सन्निकर्षः इति तार्किकैः निर्णीयते, किन्तु इन्द्रियार्थ सन्निकर्षः प्राक् खलु अपेक्षितः। तदेव अत्र अस्माभिः उच्यते। अभावस्य प्रत्यक्षत्वे स्थिते तर्हि अवश्यं कश्चित् सम्बन्धः वक्तव्यः इत्येतदर्थं कथञ्चित् कष्टेन तार्किकाः कञ्चित् सम्बन्धम् आनयन्ति, अयमेव सम्बन्धः इति वदन्ति। किन्तु इदं कदा वक्तुं शक्यते, अभावस्य प्रत्यक्षत्वं सिद्धं चेत् खलु कश्चित् सम्बन्धः अवश्यं तत्र भवेत् इति जिज्ञासा, अनन्तरं कः सम्बन्धः भवितुम् अर्हति इति विचारः, अन्ततो गत्वा निर्णयः। इयं सर्वापि प्रक्रिया कदा भवति, अभावस्य प्रत्यक्षत्वं निश्चितं चेत्, तदेव एतावता न निश्चितम् अस्ति। तर्हि कथम् अकस्मात् वक्तुं शक्यते विशेषण विशेष्य भावः सन्निकर्षः भवतु इति आशयः अस्ति ग्रन्थकारस्य। पश्यन्तु, ननु विशेषण विशेष्य भावो नाम सम्बन्धः अस्त्येव। मैवं प्रत्यक्षत्वे ह्यभावस्य स्थिते, अभावस्य प्रत्यक्षत्वं स्थितं निश्चितं चेत् कश्चित् सम्बन्धः कथञ्चित् कष्टेन स्वीकर्तव्यः आपतति, तदेव अद्यापि न स्थितम्। अभावस्य प्रत्यक्षत्वमेव प्रायः न सिद्धं खलु एतावत् पर्यन्तं। भवता यानि अनुमानानि अभावस्य प्रत्यक्षत्वे उपन्यस्तानि, तत्र सर्वत्रापि दोषः मीमांसकैः प्रदर्शितः। तर्हि अभावस्य प्रत्यक्षत्वं यावत् पर्यन्तं न सिद्धम् अस्ति, तावत् पर्यन्तं कथञ्चित् कष्टेन भवता सन्निकर्षः किमर्थं वा निरूप्यते इति आशयः अस्ति। किञ्च अभावभूतलयोः विशेषण विशेष्य भावो नास्ति इत्यपि निरूपयितुं शक्यते। पश्यन्तु, किञ्च अभावभूतले विशेषण विशेष्य भावरहिते सम्बन्धान्तररहितत्वात् मेरुविन्ध्यवत् इति विशेषण विशेष्यत्वमेव अत्र नास्ति इति। पश्यन्तु, इदम् अन्यदुत्तरं। मया एकम् अनुमानं प्रणीयते। अभावभूतलयोः कः सम्बन्धः, विशेषण विशेष्य भावः इति उक्तं, किन्तु अयं सम्बन्धः न भवितुम् अर्हति। किमर्थं, पूर्वोक्तरीत्या विशेषण विशेष्य भावः सम्बन्धान्तरपूर्वकः। तर्हि अत्र अन्यः कः सम्बन्धः अस्ति, कोऽपि सम्बन्धो नास्ति। तर्हि सम्बन्धान्तररहितत्वात् विशेषण विशेष्य भावोऽपि नास्ति इति मया अनुमानं क्रियते। उदाहरणं किं, मेरुविन्ध्यवत्, मेरुपर्वतः प्रसिद्धः, विन्ध्यपर्वतः अपि प्रसिद्धः। अनयोः विशेषण विशेष्य भावः कदापि न सिद्ध्यति। किमर्थम्, अन्यः कोऽपि सम्बन्धो नास्ति इति कृत्वा। यथा मेरुविन्ध्ययोः सम्बन्धान्तरं नास्ति इति कृत्वा विशेषण विशेष्य भावोऽपि नास्ति, तद्वत् अभावभूतलयोः अपि सम्बन्धान्तरं नास्ति इति कृत्वा विशेषण विशेष्य भावोऽपि नास्ति इति मया अनुमातुं शक्यते। अत्र कश्चित् दोषः त्वया वक्तव्यः। यदि इदं
सम्बन्धान्तररहितत्वात् मेरुविन्ध्यवत् इति विशेषणविशेष्यत्वमेव अत्र नास्ति इति कथम् असतः सन्निकर्षत्ववादः। यन्नास्त्येव सः एव सन्निकर्षो भवतु इति कथं वक्तुं शक्यते? विशेषण विशेष्य भाव सन्निकर्षः इति त्वया उच्यते, सः नास्त्येव खलु, यत् नास्ति तदेव सन्निकर्षः इति कथं वक्तव्यं? नैव वक्तव्यम् इति एकः विचारः। इतः परम् अन्तिमा युक्तिः, अभावस्य प्रत्यक्षत्वं नास्ति इत्यत्र अन्तिमा युक्तिः अत्यन्तं समीचीना युक्तिरस्ति। प्रमेय विशेषः अपि कश्चित् अत्र ज्ञातुं शक्यते इति चिन्तयामि अहम्। तत्र अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणम् इति प्रायः सर्वैः स्वीक्रियते। अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणं। घटाभावः मया ज्ञातव्यः चेत् आदौ घटज्ञानम् अपेक्षितम्। घटज्ञानम् अपेक्षितम् इत्युक्ते घटविषयकं स्मरणात्मकं ज्ञानम् अपेक्षितम्। प्रतियोगी पुरतः एव वर्तते चेत् घटाभावज्ञानं न जायते, अतः घटस्मरणं तु अवश्यम् अपेक्षितम्। अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणम्। अयं नियमः किमर्थं स्वीकृतः इत्युक्ते विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति एकः नियमः अस्ति। दण्डीपुरुषः मया ज्ञातव्यः चेत् प्रथमतः दण्डः ज्ञातव्यः। दण्डम् अजानन् कश्चित् दण्डिनं ज्ञातुं न प्रभवति इत्यर्थः। यः घटमेव न जानाति सः घटाभावम् अपि ज्ञातुं न शक्नोति इत्याशयः। तर्हि अभावज्ञानं यद् भवति खलु तत् सर्वदा सविकल्पकज्ञानमेव इति नैयायिकैः स्वीकृतं वर्तते। अभावज्ञानं निर्विकल्पकं न भवितुम् अर्हति। अभावज्ञाने घटः प्रतियोगितया विशेषणत्वेन भात्येव। प्रतियोगी अविषयक अभावमात्र विषयकं ज्ञानं किमपि नास्ति। अभावज्ञानं चेत् तत् सप्रतियोगिकम् एव भवति। प्रतियोगिनं विना अभावः ज्ञातुं न शक्यते इति नैयायिकानाम् आग्रहः वर्तते। अनेन किं ज्ञायते? अभावज्ञानं सर्वदा सविकल्पकज्ञानमेव भवति। तर्हि पश्यन्तु, अभावज्ञानं यदि सविकल्पकज्ञानम् इति निश्चयो वर्तते तर्हि अहम् एकम् अनुमानं करोमि। किम्? अभावः प्रत्यक्षो न भवति निर्विकल्पक अनर्हत्वात् अतीन्द्रियवस्तुवत्। यस्य निर्विकल्पकज्ञानं भवितुम् अर्हति स एव प्रत्यक्षः इति स्थितिः। अभावस्य निर्विकल्पकज्ञानं नैव भवितुम् अर्हति इति कृत्वा अभावस्य प्रत्यक्षत्वं नास्ति इति अनुमानेन साधयितुं शक्यते। पश्यन्तु, दार्शनिकाः केचन भावो नाम कः इत्यत्र लक्षणं वदन्ति। निर्विकल्पकज्ञानविषयो भावः, निर्विकल्पकबुद्धिबोध्यो भावः, तद्भिन्नः अभावः। यस्य निर्विकल्पकज्ञानं भवितुम् अर्हति सः भावः इति उच्यते। इदानीम् अभावस्य निर्विकल्पकज्ञानमेव न भवितुम् अर्हति इति निश्चयो वर्तते। तत् किमर्थम् इति स्मरन्तु। यतो हि अभावज्ञाने सर्वदा प्रतियोगी अपि प्रकारतया भासते। तस्मात् प्रकारतया भासते चेत् सप्रकारकज्ञानं किल तत्। निष्प्रकारकं चेत् निर्विकल्पकमिति वक्तुं शक्यते। अभावज्ञानं सप्रकारकं न निर्विकल्पकं। तर्हि अहम् अनुमानं करोमि अभावः प्रत्यक्षो न भवितुम् अर्हति निर्विकल्पक अनर्हत्वात् अतीन्द्रियवस्तुवत्। अतीन्द्रियं वस्तु प्रत्यक्षस्य विषयो वा? न। कुतः? निर्विकल्पक अनर्हत्वात्। अतीन्द्रियस्य वस्तुनः ज्ञानं कथं स्यात्? शब्दप्रमाणेन वा स्यात्, अनुमानप्रमाणेन वा स्यात्। अनुमानप्रमाणेन वा तद्विषयकज्ञानं जायेत, तदानीं सप्रकारकज्ञानं किल तत्। तर्हि निर्विकल्पक अनर्हत्वं कस्मिन् अतीन्द्रियवस्तुनि वर्तते? प्रत्यक्षत्व अभावोऽपि अतीन्द्रिये वस्तुनि वर्तते। तर्हि अतीन्द्रिये पदार्थे मया व्याप्तिः गृहीता। का व्याप्तिः? यत्र निर्विकल्पक अनर्हत्वं तत्र प्रत्यक्षत्वाभावः। तथा च अयम् अभावोऽपि तथा निर्विकल्पक अनर्हः। तर्हि अभावे निर्विकल्पक अनर्हत्वं वर्तते। तेन हेतुना अभावे प्रत्यक्षत्व अभावः मया साधयितुं शक्यते इत्याशयेन अग्रिमा कारिका तदधस्ताद् विद्यमानं गद्यमपि पश्यन्तु। किञ्च प्रतियोगि स्मृतिर्न स्यादादितो निर्विकल्पके ततश्च सविकल्पेन एव अभावज्ञानमिच्छसि त्वम् इच्छसि। हे तार्किक, त्वम् अभावज्ञानं सविकल्पकेन एव इच्छसि। सविकल्पकत्वेन एव अभावज्ञानं त्वम् इच्छसि। कुतः इत्युक्ते तत्र कारणं स्मर्तव्यम्। प्रतियोगिज्ञानं प्रथमतः अपेक्षितं। प्रतियोगिज्ञानं किमर्थम् अपेक्षितम् इत्युक्ते विशेषणज्ञानं विशिष्टज्ञानं कारणम् इति कृत्वा। तस्मात् एवम् अनुमीयते मया। किम् अनुमीयते? अभावः प्रत्यक्षो न भवति निर्विकल्पक अनर्हत्वात् अतीन्द्रियवस्तुवत् इति जातम्।
एतावत्पर्यन्तं महता प्रबन्धेन तार्किकाणां यानि अनुमानानि तत्र दोषाभिधानं कृतम् अस्माभिरपि कानिचित् अनुमानानि उक्तानि यत्र अभावस्य प्रत्यक्षत्वं नास्ति इति साधितम्। तर्हि इतः परं किं कर्तव्यं? प्राभाकरस्य मतं प्रति गन्तव्यम् अस्ति। अतः निगमनवाक्यमेकम् उच्यते, तदेवं नैयायिक वैयात्य निरोधात् अनुपलम्भवेद्य एव अभावः इति स्थितम्। वैयात्यमित्युक्ते गर्वः अथवा धार्ष्ट्यं। नैयायिकानां यद् धार्ष्ट्यं तस्य खण्डनमस्माभिः कृतम् अस्ति। अतः अनुपलम्भ प्रमाणवेद्यः एव अभावः न तु प्रत्यक्ष प्रमाणवेद्यः इति एतावत्पर्यन्तं स्थितम्। इतः परं गद्यं नास्ति, केवलं श्लोकाः सन्ति। अत्यन्तं सरलः विचारः, विचारद्वयम् एव अवशिष्टम् अस्ति। प्राभाकरस्य मते अनुपलब्धि प्रमाणं नास्ति खलु, तत्र किं कारणम् इत्यादि विचारः अस्ति। द्वितीयं अतिरिक्तानि कानिचित् प्रमाणानि पौराणिकैः अङ्गीक्रियन्ते, सम्भव प्रमाणमिति वदन्ति, ऐतिह्यम् इति किञ्चित् प्रमाणत्वेन स्वीकुर्वन्ति। तेषामपि यथायोगं षट्सु एव अन्तर्भावः कथं भवति, निगमनं च इति एतावानेव अंशः अस्य भागस्य अवशिष्टः अस्ति। पश्यन्तु, अत्यन्तं सरलः विचारः। श्लोकद्वयेन प्राभाकर-निराकरणम् अस्ति। इतः परम् अभावाख्यं तु वस्त्वेव नास्तीत्याह प्रभाकरः। प्राभाकरमीमांसकाः किं वदन्ति इत्युक्ते अभावः तैः नाङ्गीक्रियते। अभावाख्यः कोऽपि पदार्थः एव नास्ति इति वदन्ति। अभावो नास्ति चेत् अभावज्ञानार्थं किं प्रमाणम् इति चिन्ता तैः कर्तव्या वा? पश्यन्तु, तेषां कीदृशं मतम् अस्ति। यत्र अस्माकं भूतले घटो नास्ति इति ज्ञानं जायते, भूतले घटाभावः, सः घटाभावः अधिकरणरूपः इति वदन्ति। घटाभावः इति कोऽपि पृथक् पदार्थो नास्ति, घटाभावः भूतलमेव इति तेषाम् आशयः। अभावस्य पृथक् पदार्थत्वं न अङ्गीकुर्वन्ति। तर्हि किं जातं? तेषां मते अभावग्रहणं केन प्रमाणेन इति चर्चायाः अपेक्षा अस्ति वा? नैव अपेक्षा अस्ति। अभावः एव येन नाङ्गीक्रियते सः प्राभाकरः अभावग्रहणार्थं किं प्रमाणम् इति चर्चायां भागं गृह्णीयात् वा? सः चर्चामेव न करोति, सः अस्मान् परिहसति, अस्माकं परिहासं करोति। भोः, यद् नास्ति एव तत् कथं गृह्यते इति भवता चर्चा क्रियते इति सः अस्माकम् उपहासं करोति। अयमेव कारिकायाः अर्थः। अभावाख्यं तु वस्त्वेव नास्तीत्याह प्रभाकरः। प्रभाकरः आह वदति, किं वदति? अभावाख्यं वस्तु नास्ति इति वदति। अतः किं? तेन प्रमाणचिन्तामेव एनां परिहसत्यसौ। सः इमां चिन्तां परिहसति। अस्माभिः महतः प्रबन्धेन तत्र चर्चा कृता खलु, नैयायिकैः सह कलहः कृतः, अनुपलब्धि इति पृथक् प्रमाणं त्वया अपि अङ्गीकर्तव्यम् इत्येतत् सर्वं चिन्तितं खलु। सः सर्वामपि वृथा भवन्तः चिन्तनं कुर्वन्ति, अभावः इति वस्तुएव नास्ति इति आशयः अस्ति तस्य। तेन प्रमाणचिन्ताम् एव एनां परिहसति असौ इति स्थितिः। सम्यक्? इदानीं खण्डनं किमस्ति इत्युक्ते अभावः इति एकः पदार्थो वर्तते इति तावदेव वक्तव्यम्। अभावः इति कश्चित् पदार्थः अस्ति चेत् इयं चिन्ता तु त्वयापि कर्तव्या आपतति। किन्तु अभावस्य पृथक् पदार्थत्वम् अधुना ग्रन्थकारेण न निरूप्यते, किन्तु कालान्तरे, कालान्तरे इत्युक्ते उत्तरार्धं वर्तते खलु, प्रमेयनिरूपणावसरे अभावस्य अपि पदार्थत्वम् अस्ति इति साधयिष्यते। तर्हि वक्ष्यमाणरीत्या इति अत्र ग्रन्थकाराः प्रयोगं कुर्वन्ति। पश्यन्तु, तमप्यपाकरिष्यामः पदार्थानां समर्थने। प्रभाकरस्येन्मतं तस्यापि अपाकरणं वयं कुर्मः। कदा कुर्मः? पदार्थानां समर्थनं यस्मिन् ग्रन्थभागे क्रियते तस्मिन् भागे कुर्मः। तदेवं निष्प्रतिद्वन्द्वा षट्प्रमाणी समर्थिता। षण्णां प्रमाणानां समाहारः षट्प्रमाणी, पंचानां वटानां समाहारः पंचवटी इति वत्। षट्प्रमाणी इदानीं निष्प्रतिद्वन्द्वा, न विद्यते प्रतिद्वन्द्वः यस्याः, सा षट्प्रमाणी निष्प्रतिद्वन्द्वा। यतोहि ये प्रतिद्वन्द्विनः आसन् तेषां तैः आक्षिप्तानां प्रश्नानाम् उत्तरम् अस्माभिः दत्तमस्ति। तर्हि एवं रूपेण षट्प्रमाणी मीमांसकैः, भाट्टमीमांसकैः अस्माभिः एतावत्पर्यन्तं समर्थिता इति प्रायः उपलब्धिप्रमाणस्य विषयः समाप्तः वर्तते। इतः परं सम्भवः इति पृथक् प्रमाणम्
ऐतिह्यम् इति पृथक् प्रमाणम् इति कैश्चित् स्वीक्रियते तन्न कर्तव्यं षट्सु प्रमाणेषु उचितरीत्या तत्र अन्तर्भावः कारयितुं शक्यते इति बोधयितुम् अग्रिमः विचारः। सम्भवादेः अन्तर्भावः इति लिखितं, किन्तु षट्सु अन्तर्भावः इति अस्माभिः तत्र ज्ञातव्यं वर्तते। आदौ सम्भवप्रमाणं नाम किम्, ऐतिह्यञ्च किम् इति किञ्चित् संक्षेपेण निरूपयामि। अत्यन्तं सरलः विचारः अस्ति, इतः परं तत्र बुद्धिवेदना नास्ति एव, सरलाः विचाराः सन्ति। कस्यचित् देवदत्तस्य निकटे 1000 रूप्यकाणि सन्ति इति केनचित् प्रमाणेन मया अवगतं। देवदत्तस्य निकटे 1000 रूप्यकाणि सन्ति इति मया अवगतं। मां प्रति कश्चित् पृच्छति तस्य निकटे 100 रूप्यकाणि सन्ति न वा इति। अहं वदामि 100 सन्ति। केन प्रमाणेन अवगतं? यस्य देवदत्तस्य निकटे 1000 रूप्यकाणि वर्तन्ते तस्य निकटे 100 वर्तन्ते न वा इति यदा प्रश्नः 100 वर्तन्ते इति उत्तरम् उक्तं। किन्तु केन प्रमाणेन मया अवगतम् इत्युक्ते सम्भवप्रमाणेन अवगतम् इति केचन वदन्ति। सम्भवति इति सम्भवप्रमाणं नाम अन्तर्भावः। न्यूनसङ्ख्यायां अधिकसङ्ख्यायां न्यूनसङ्ख्यायाः अन्तर्भावः एव सम्भवः इति किञ्चित् प्रमाणं वर्तते इति आशयः। पश्यन्तु, खारी इति प्रमाणविशेषः, अनन्तरं प्रस्थः इति अन्यः परिमाणविशेषः इति मया वक्तव्यं। परिणाम इति उक्तं चेत् दुष्टं। प्रस्थपरिमाणं किञ्चित् वर्तते, खारी परिमाणम् इति किञ्चित् वर्तते। तत्र खारी परिमाणं प्रस्थपरिमाणापेक्षया अधिकं। तर्हि यस्य निकटे खारी परिमितं धान्यं वर्तते तस्य निकटे प्रस्थपरिमितं धान्यं वर्तते न वा इत्युक्ते वर्तते। कथम्? अधिकपरिमाणे न्यूनपरिमाणम् अन्तर्भवति। अयम् अन्तर्भावः एव सम्भवप्रमाणम् इति कैश्चित् उच्यते। इदं जातं सम्भवप्रमाणं नाम किम् इत्यस्य किञ्चित् निरूपणम्। ऐतिह्यम् इत्युक्ते जनश्रुतिः, प्रवादः। सर्वेपि एवमेव वदन्ति। तत्र किञ्चित् कुग्रामं भवन्तः गच्छन्तु, तत्र सर्वेपि जनाः वदन्ति तस्य वृक्षस्य समीपं न गच्छतु। किमर्थं? तस्मिन् वृक्षे पिशाचः वर्तते, तस्मिन् वृक्षे यक्षस्तिष्ठति इति वदन्ति। किं प्रमाणम् इत्युक्ते सर्वे तथैव वदन्ति। प्रवादो जातः। प्रवादमात्रम् ऐतिह्यम् इति तस्य किञ्चित् नाम कृतं। प्रवादमात्रशरणं वाक्यं यत् तत् ऐतिह्यम् इति उच्यते। एवं रूपेण सम्भवः इति किञ्चित् पृथक् प्रमाणं वर्तते, ऐतिह्यम् इति पृथक् प्रमाणं वर्तते इति केचन वदन्ति। किन्तु तत्र मीमांसकाः किं वदन्ति? मीमांसकाः स्वच्छचेतसः सन्ति, शुद्धं मनः, शुद्धा बुद्धिः वर्तते मीमांसकानाम्। अतः ते किं वदन्ति इत्युक्ते सम्भवस्य पृथक् प्रमाणत्वं नापेक्षितं, तत्र सम्भवः अनुमाने एव अन्तर्भवति इति साधयिष्यते। ऐतिह्यम् इत्युक्ते प्रवादमात्रं वाक्यमिति खलु उक्तं, तत्तु प्रायेण अप्रमाणमेव। सर्वेपि वदन्ति इति किञ्चित् प्रमाणं नास्ति। सर्वेपि एवमेव वदन्ति इति किञ्चित् प्रमाणमस्ति वा? न। मूलं यदि अस्ति तर्हि तत् प्रमाणत्वेन कुत्रचित् स्वीक्रियते। मूलं यदि नास्ति, मूलरहितं प्रवादमात्रशरणं वाक्यं तु अप्रमाणमेव इति मीमांसकानां निश्चयः। एतदेव इदानीं मया यदुक्तं तत् केवलं श्लोकरूपेण अस्माभिः ज्ञातव्यमस्ति, तदानीं विषयः परिपूर्णो भविष्यति। पश्यन्तु, ये तु सम्भवमैतिह्यम् इति मानान्तरं विदुः ते अनुमाने च शाब्दे च चोरवृत्तिमुपाश्रिताः इति। केचन सम्भवम् ऐतिह्यं चेति मानान्तरं विदुः, जानन्ति, सम्भवस्य ऐतिह्यस्य च पृथक् प्रमाणत्वं स्वीकुर्वन्ति। ते कीदृशाः? चोरवृत्तिम् उपाश्रिताः इति ग्रन्थकाराः अभिप्रयन्ति। इत्युक्ते अनुमानप्रमाणेन वेद्यं यत् प्रमेयं तत् अनुमानप्रमाणात् अपहृत्य सम्भवप्रमाणवेद्यमिति वदन्ति। चोरितवन्तः, अनुमानप्रमाणस्य प्रमेयं चोरितवन्तः इमे इति। चोरवृत्तिम् उपाश्रिताः। वस्तुतः अनुमानेन एव
संख्यायां न्यूनसंख्यायाः अन्तर्भावः अनुमानप्रमाणेन एव ज्ञातुं शक्यते। तदर्थं किञ्चित् पृथक् प्रमाणं नापेक्षितं। किन्तु ये सम्भवस्य पृथक् प्रमाणत्वम् अङ्गीकुर्वन्ति ते कीदृशाः? अनुमानप्रमाणस्य प्रमेयम् अपहृतवन्तः, अतः चोरवृत्तिम् उपाश्रिताः इति तेषां निन्दा प्रथमतः क्रियते। तत्र निन्दायां किमपि तात्पर्यं नास्ति, निन्दा कर्तव्या इत्येतदर्थं निन्दा न कृता, किन्तु इदं ज्ञापनीयं, पृथक् प्रामाण्यं नैव स्वीकर्तव्यमस्ति। अनुमानेन एव तादृशस्थले अपि प्रमेयं ज्ञातुं शक्यते इति आशयः। ये तु सम्भवमैतिह्यम् इति मानान्तरं विदुः ते अनुमाने च शाब्दे च चोरवृत्तिमुपाश्रिताः। इदं जातं, प्रतिज्ञावाक्यं जातम्। इतः परं संभव प्रमाणं नाम किम् इति उदाहरणपुरस्सरं श्लोकेन अनेन कथयन्ति। यत् सहस्रादि संख्यासु शतादे सत्त्ववेदनम्, सहस्र संख्यायां शतसंख्या अंतर्भवति इति यत् वेदनं ज्ञानं तत् संभव प्रमाणेन भवति। तस्य उदाहरणमिदं। सहस्रादि संख्यासु शतादे सत्त्ववेदनं यत् तत्संभवः इति दूरे अन्वयः अस्ति। इदमेकम् उदाहरणं। द्वितीयम् उदाहरणं किं? कार्यादि परिमाणेषु प्रस्थादिग्रहणं च यत् तत्संभवः इति अन्वयः। यथा मया पूर्वमुक्तं, खारी परिमाणम् इत्युक्ते प्रस्थापेक्षया महत्परिमाणं। तर्हि तस्मिन् कार्यादि परिमाणे प्रस्थादि परिमाणम् अंतर्भवति। प्रस्थम् अपि विद्यते, प्रस्थस्य सत्त्वं ज्ञातुं शक्यते। केन प्रमाणेन? संभव प्रमाणेन इति वदन्ति। कार्यादि परिमाणेषु प्रस्थादि ग्रहणं च यत् तत्संभव इति प्राहुः। ये जनाः संभवस्य पृथक् प्रामाण्यं स्वीकुर्वन्ति ते एतादृशम् उदाहरणम् उक्त्वा किं वदन्ति? अन्तर्भावो हि संभवः, अधिकसंख्यायां न्यूनसंख्यायाः अन्तर्भावः संभवः इत्युच्यते इति तेषां मतम्। इतः परं श्लोकद्वयेन तस्य खण्डनं भविष्यति। इत्युक्ते अनुमाने एव अन्तर्भावः कर्तुं शक्यते। अनुमानप्रमाणेन एव शतसंख्या सहस्रसंख्यायाम् अन्तर्भवति इति ज्ञातुं शक्यते। तदर्थं पृथक् प्रमाणस्य संभवाख्यस्य अपेक्षा नास्ति इति आशयः अस्ति। पश्यन्तु, तच्चानुमानिकं ज्ञानम् इच्छन्ति स्वच्छचेतसः। मीमांसकाः सन्ति स्वच्छचेतसः। स्वच्छञ्चेतः येषां मीमांसकानां ते स्वच्छचेतसः ते इदं ज्ञानम् आनुमानिकम् इति इच्छन्ति। तच्चानुमानिकं ज्ञानम् इच्छन्ति स्वच्छचेतसः। कथम् अनुमानं? तत्र व्याप्तिग्रहः जातः अस्ति वा? कीदृशी व्याप्तिः वा अत्र विवक्षिता अस्ति? अनुमानप्रयोगः कीदृशः स्यात् इति एतत् अग्रिमेण श्लोकेन उच्यते। एकस्य तावत् द्वित्वादौ समावेशनिरीक्षणात्। द्वित्वे एकत्वसंख्या अन्तर्भवति इति अस्माभिः ज्ञातुं शक्यते। कथम् इत्युक्ते किं नाम द्वित्वम् इति प्रथमतः ज्ञातव्यम्। अपेक्षाबुद्धिजन्यं द्वित्वं। द्वित्वमिति संख्या। नैयायिकैः संख्या इति कश्चित् गुणः अङ्गीकृतः अस्ति खलु। एकत्वं, द्वित्वं, त्रित्वं, चतुष्त्वम् इति संख्याः वर्तन्ते। तर्हि द्वित्वमिति संख्या, द्वित्वसंख्यायाम् एकत्वसंख्या अन्तर्भवति। इदं कथं ज्ञातुं शक्यते इत्युक्ते द्वित्वं कथं जायते इति ज्ञातव्यम्। द्वित्वं जायते इत्युक्ते आश्चर्यं मास्तु। द्वित्वादि संख्या तु सर्वत्र अनित्या एव। द्वित्वादिकं तु सर्वत्र अनित्यमेव इति उक्तम्। अनित्यमेव इत्युक्ते जायते, नश्यति इति आशयः। तर्हि अपेक्षाबुद्धिजन्यं द्वित्वम् इति तार्किकाः वदन्ति। का नाम अपेक्षाबुद्धिः? अयमेकः, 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 अयमेकः इति अनेक एकत्वबुद्धिः या सा अपेक्षाबुद्धिः इत्युच्यते। तया अपेक्षाबुद्ध्या द्वित्वं वा, त्रित्वं वा, चतुष्त्वं वा जायते इति प्रक्रिया वर्तते। तर्हि द्वित्वसंख्यायाम् एकत्वसंख्या अन्तर्भवति इति निरीक्षितुं शक्यते, ज्ञातुं शक्यते इति आशयः। एकस्य तावत् द्वित्वादौ समावेशनिरीक्षणात्। द्वित्वादौ एकस्य समावेशः वर्तते इति निरीक्षणम् अस्माभिः कर्तुं शक्यते। अतः एतादृशनिरीक्षणात् किं ज्ञायते? ज्ञायतेऽधिकसंख्यायाम् अल्पसंख्यासमन्वयः। अधिकसंख्यायाम् अल्पसंख्यासमन्वयो वर्तते।
अधिकसंख्या व्याप्या अल्पसंख्या व्यापिका सहस्रे शतमन्तर्भवति। इदं ज्ञातव्यम्। अत्र किञ्चित् कदाचित् बुद्धिक्लेशः स्यात्। अधिकसंख्या व्याप्या न्यूनसंख्या व्यापिका। किमर्थं? न्यूनसंख्या अस्ति चेत् अधिकसंख्या भवेत् इति नियमो नास्ति। अधिकसंख्या अस्ति चेत् तत्र न्यूनसंख्या अवश्यम् अन्तर्भवति इति नियमः अस्ति। अधिकसंख्या व्याप्या न्यूनसंख्या व्यापिका इति ज्ञातव्यम्। ज्ञायते अधिकसंख्यायाम् अल्पसंख्या समन्वयः ततश्च व्याप्तिविज्ञानात् अल्पसंख्याशतादयः सहस्रादिषु गम्येरन् अधिकत्वेन हेतुना। अयं तन्न्यूनसत्ताकधनवान् तदधिकसंख्याकधनवत्वात् इत्यादि अनुमानप्रयोगाः प्रौढग्रन्थेषु प्रसिद्धाः सन्ति। तर्हि अनुमानेन एव इदं ज्ञातुं शक्यते यस्य निकटे 1000 रूप्यकाणि वर्तन्ते तस्य निकटे अवश्यं 100 रूप्यकाणि वर्तन्ते इति अनुमानप्रमाणेन अवगन्तुं शक्यते। पश्यन्तु, ततश्च व्याप्तिविज्ञानात् अल्पसंख्याशतादयः सहस्रादिषु गम्येरन्। सहस्रादिषु शतादयः गम्येरन् ज्ञायेरन् ज्ञातुं शक्येरन्। किमर्थं? यतः हेतु अधिकत्वेन हेतुना इति। एवमेव परिमाणस्थले अपि तथैव परिमाणेष्वपि अधिकादल्पवेदनं। यत्र अधिकमस्ति तत्र अल्पमस्त्येव इति अनुमानप्रमाणेन ज्ञातुं शक्यते। तथैव परिमाणेष्वपि अधिकादल्पवेदनम् ऊह्यम् अनुमेयम् इति अनुमानत्वसम्भवात् सम्भवो हतः। एतादृशस्थले अनुमानं सम्भवति किल, तर्हि सम्भवः इति पृथक् प्रमाणं हतं गतं तत्तु खण्डितं वेदितव्यम् इति सम्भवस्य कथम् अनुमाने अन्तर्भावः इति जातम्। इतः परम् अन्तिमः विचारः ऐतिह्यं पृथक् प्रमाणं न वा? आदौ किं नाम ऐतिह्यं? मया प्राकेव निरूपितं तदत्र श्लोके एव वर्तते। प्रवादमात्र शरणं वाक्यमैतिह्यमुच्यते। सर्वेपि जनाः एवमेव वदन्ति। सर्वेपि वदन्ति। प्रवादमात्रं जनश्रुतिः इति तस्य अपरं नाम। उदाहरणं वटे वटे वैश्रवणस्तिष्ठति इत्यादिकं यथा। वैश्रवणः कुबेरः। मया यक्षस्तिष्ठति इति श्रुतम्, अत्र वैश्रवणः। कुबेरोऽपि यक्षराजः किल। तर्हि एतादृशं कञ्चित् ग्रामं गच्छन्तु भवन्तः, तत्र वृद्धाः सर्वेपि वदन्ति तत्र अस्य वृक्षस्य समीपं न गच्छतु। किमर्थं? तत्र यक्षस्तिष्ठति। सर्वेपि एवमेव वदन्ति। तत्र इदम् ऐतिह्यम् इति केचन आहुः। प्रवादमात्र शरणं वाक्यमैतिह्यमुच्यते। वटे वटे वैश्रवणस्तिष्ठति इत्यादिकं यथा। तत् प्रायः मूलराहित्याद् अप्रमाणतया इष्यते। भोः, एतादृशं वाक्यं तदैव प्रमाणं स्यात् यदि मूलप्रमाणं दृढं स्यात्। सर्वेपि एवमेव वदन्ति किन्तु मूलं नास्ति। आप्तोक्तत्वं निश्चेतुं शक्यते वा? न निश्चेतुं शक्यते। तर्हि मूलप्रमाणं यत्र नास्ति तत्र ऐतिह्यं प्रमाणत्वेन न अङ्गीक्रियते। तत्र प्रायः इत्युक्ते मोस्ट् प्रोबेबली तत् अप्रमाणमेव। तत् प्रायो मूलराहित्यादप्रमाणतया इष्यते। अस्तु, एतदुपरि पौराणिकैः प्रश्नः क्रियते। भोः, तर्हि रामायणस्य महाभारतस्य भागवतस्य च का कथा? तेषां प्रामाण्यं कथं भवता वक्तुं शक्यते इति प्रश्नः। ननु एवं कृष्णरामादि कथा अपि कथं हि वः? भवतां मते तस्य प्रामाण्यं कथं तस्याः कथायाः प्रामाण्यं कथं वक्तव्यं? प्रायः किम् ऐतिह्यम् अप्रमाणतया इष्यते इति भवान् वदति। तर्हि तव मते, तव मीमांसकस्य मते, युष्माकं मते का स्थितिः? कृष्णकथा अपि अप्रामाणिकी स्यात्, रामायणमपि अप्रमाणं स्यात् इत्युक्ते न। ननु एवं कृष्णरामादि कथा अपि कथं हि वः? तत्र किमुच्यते भवता? मैवं स्मृतिवत् आप्तोक्तिप्रसिद्ध्या मूलसम्भवात्। स्मृतीनां यथा वेदाविरुद्धत्वात् वेदमूलकत्वात् प्रामाण्यम् इष्यते, तद्वत् कृष्णरामादि कथानामपि मूलप्रमाणदार्ढ्येन प्रामाण्यम् इष्यते। तत्र स्मर्यमाणकर्तृकत्वम् अस्ति। तत्र वाल्मीकिः स्वयम् उक्तवान्, अहं प्रमाणेन रामकथां ज्ञात्वा रचयामि इति ग्रन्थकर्ता स्वयमेव लिखति। तर्हि तत्र आप्तोक्तः
आप्तः इत्युक्ते यथार्थवक्ता इति भवन्तः जानन्ति। तर्हि वाल्मीकेः आप्तत्वनिश्चयः वर्तते इति कृत्वा वाल्मीकिना रचिते रामायणे अपि प्रामाण्यनिश्चयो वर्तते इत्याशयः। यथा स्मृतेः वेदमूलकत्वेन प्रामाण्यं तद्वत् रामकृष्णादि कथानामपि आप्तप्रणीतत्वात् प्रामाण्यं मीमांसकैः अङ्गीक्रियते। ऐतिह्यम् अप्रमाणतया इष्यते इत्युक्ते मूलराहित्यं वर्तते, मूलप्रमाणं नास्ति चेत् तत् स्मर्तव्यं। तत्प्रायो मूलराहित्यादप्रमाणतया इष्यते। ननु एवं कृष्णरामादि कथाभिः कथं हि वः मैवं स्मृतिवत् आप्तोक्ति प्रसिद्ध्या मूलसंभवात् मानांतर अविरोधाच्च शाब्दमेव हि तादृशं। तर्हि तादृशस्थले शब्दप्रमाणे एव अन्तर्भावं कुर्मः, पृथक् प्रमाणत्वं न स्वीकुर्मः इति स्थितिः। किञ्च कृष्णादिवृत्तान्त साधुता साधु साधिता न्याय निर्णयकारेण पुरुषोत्कर्ष साधने। अस्माकं दुर्भाग्यं वर्तते, अयं ग्रन्थः अधुना न उपलभ्यते। न्याय निर्णयः इति कस्यचित् ग्रन्थस्य नाम। तत्र ग्रन्थकाराः सप्रमाणं कृष्णादिवृत्तान्तानां प्रामाण्यं साधितवान् अस्ति, साधु साधिता इति। किञ्च कृष्णादिवृत्तान्त साधुता साधु साधिता केन न्याय निर्णयकारेण, किन्तु न उपलभ्यते ग्रन्थः। किं कुर्मः पश्यतु। तर्हि इदानीं किं जातं, निगमनं प्रति आगताः वयं। तस्मात् कुत्रचित् ऐतिह्यं सत्यं चेत् शाब्दमेव तत् मूलप्रमाणमस्ति। मूलप्रमाणम् इत्युक्ते स्मृतिस्थले वेदः मूलं, रामायणं भागवतम् इत्यादिषु आप्तवचनत्वम् अस्ति चेदेव प्रामाण्यं। मूलं किम् इति ज्ञातव्यम्। तस्मात् कुत्रचित् ऐतिह्यं सत्यं चेत् शाब्दमेव। तर्हि शब्दप्रमाणे अन्तर्भवति, पृथक् प्रामाण्यं तु नाङ्गीकर्तव्यम्। अतः षडेव मानानि मानयन्ति मनीषिणः। मनीषिणः वयं मीमांसकाः षट् एव प्रमाणानि अङ्गीकुर्मः। ऐतिह्यं सत्यं चेत् शाब्दमेव। प्रायः मूलं राहित्यात् तद् अप्रमाणतया एव इष्यते। एवमेव सम्भवस्य अनुमाने अन्तर्भावप्रकारश्च अस्माभिः दर्शितः। तस्मात् किं षडेव मानानि मानयन्ति मनीषिणः। इतः परम् अन्तिमा एका युक्तिः वर्तते शास्त्रदीपिकायाम्, इयम् उदाहृता अपि वर्तते, प्रसिद्धा युक्तिः। रामायणे जाबालिवचनं रामं प्रति एकं वर्तते। राम षड्युक्तयो लोके याभिः सर्वोऽनुदृश्यते इति रामायणस्य वचनं। हे राम, लोके षट् युक्तयः सन्ति, याभिः सर्वोऽपि जन्तुः पश्यति, ज्ञानं प्राप्नोति। षड्युक्तयः इत्युक्ते षडेव प्रमाणानि इति रामायणेऽपि उक्तमस्ति। पश्यन्तु, राम षड्युक्तयो लोके याभिः सर्वोऽनुदृश्यते इति रामायणेऽप्युक्तं, तस्मात् सर्वं सुमङ्गलम्। तर्हि रामायणेऽपि इदं वर्तते, षट् प्रमाणानि सन्ति। तैः प्रमाणैः एव तत्तत्प्रमेयविशेषाः मनुष्यैः ज्ञातुं शक्यन्ते। तस्मात् षडेव प्रमाणानि सन्ति, न न्यूनानि नाप्यधिकानि। तस्मात् सर्वं सुमङ्गलम् इति ग्रन्थान्ते मङ्गलं भवतु इति आशासानाः ग्रन्थकाराः स्वीयां वाचम् उपसंहरन्ति। तस्मात् सर्वं सुमङ्गलम् इति। प्रायः दिनत्रयेण अनुपलब्धिपरिच्छेदः पङ्क्तिशः अस्माभिः पठितः वर्तते। यथामति यथासमयञ्च निरूपयितुं मया प्रयासः कृतः। यथा वाट्सप् ग्रुप् मध्ये उक्तम्, अद्य इयम् अन्तिमा कक्षा आसीत्। सर्वस्यापि रेकार्डिंग यूट्यूब मध्ये उपलभ्यते। पुनः पुनः श्रवणं मननं च कृत्वा भवन्तः सर्वे दार्ढ्यं सम्पादयन्तु इति निवेदनम्। तर्हि समापयामः वा आचार्याः? मङ्गलं करोमि, अनन्तरं भवन्तः वदिष्यन्ति। आम्। आचार्यमतपाथोधौ बालानपि निनीशतां, भीमतां कोऽपि गोपालपोतः पोत इवास्तु नः। सारस्वत ग्रन्थाध्ययनमाला इति या इयं कार्यशाला प्रचलति, तत्र द्वितीये कुसुमे मानमेयोदय ग्रन्थस्य पाठः प्रचलति। तत्र अनुपलब्धिपरिच्छेदं निरूपितवद्भ्यः आचार्य पुष्करवर्येभ्यः
कर्णाटकविश्वविद्यालयपक्षतः, वेदविज्ञानगुरुकुलपक्षतः, वेदविज्ञानशोधसंस्थानपक्षतः च हार्दान् धन्यवादान् समर्पयामि।